येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यजम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिदानतोऽस्मि। वृत्तो भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानमति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अस्तु, इको गुणवृद्धि इति सूत्रम् अधिकृत्य चर्चा क्रियते स्म। तत्र इक् परिभाषा इति प्रसिद्धा। यत्र यत्र गुणवृद्धिशब्दाभ्यां गुणवृद्धिः विधीयते तत्र इको गुणवृद्धिः इति सूत्रम् उपतिष्ठते। तत्र इकः इति षष्ठ्यन्तस्य पदस्य तत्र समावेशः भवति। तत्र इदं परिभाषासूत्रं परिभाषायाः प्रवृत्तौ लिङ्गम् अपेक्षितं। लिङ्गं च गुणशब्दद्वारा गुणस्य विधानं, वृद्धिशब्दम् उच्चार्य वृद्धेः विधानम् इति च अत्र लिङ्गम्। इयं परिभाषा प्रवर्तते तत्र यत्र गुणवृद्धिशब्दाभ्यां गुणवृद्धिः विधीयते। प्रवर्तते इक् परिभाषा किं करोति इति चेत् इकः इति एकं षष्ठ्यन्तं पदम् उपस्थापयति। एकं षष्ठ्यन्तं पदं नूतनतया तत्र वाक्यार्थे प्रविष्टा भवति, प्रविष्टं भवति इदं पदम्। एवं च अङ्गस्य गुणो भवति, अङ्गस्य वृद्धिर्भवति इति चेत् तत्र इकः अङ्गस्य गुणो भवति, इकः अङ्गस्य वृद्धिर्भवति इति एवं वाक्यार्थः सम्पद्यते। एवं चर्चा चर्चिता अस्माभिः खलु। तत्र वृत्तिकारेण एतत् सर्वं तत्र उपन्यस्तम्। इदानीम् अग्रे पश्यामः। दृश्यते वा? आम्। कियत्पर्यन्तं चर्चितम् अस्माभिः? प्रवृत्तिं दर्शयति, वक्षति सार्वधातुकार्धधातुकयोः अङ्गस्य गुणः इति इक एव वेतितव्यः, तरति नयति भवति एतत् सर्वं प्रदर्शितं स्यात् खलु। वृद्धिः अलावेति आं आकार्षेति। महोदय। इदानीं वृत्तिमेव पश्यामः। एकवारं वृत्तिं पठन्तु आदितः। इको गुणवृद्धि इति सूत्रस्य काशिकावृत्तिमध्ये वृत्ति या लिखिता वर्तते, वृत्तिं तां वृत्तिं पठन्तु एकवारम् आदितः। परिभाषेयं स्थानि नियमार्थ इति अस्ति। इयं वृत्तिः पठ्यताम्। एकः कश्चित् पठति चेत् परिभाषेयं पठतु। स्थानि नियमार्थ। स्थाने नियमार्थ। ओ हा। अत्र आकारः त्यक्तः, दोषः। अस्तु अस्तु, नियमार्थ। अनियमप्रसङ्गे नियमो विधीयते। वृद्धिगुणौ स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ। इक एव स्थाने वेदितव्यौ। क्षम्यताम्, एकं निमिषम्। नाम वृद्धिगुणौ स्वसंज्ञया शिष्यमाणौ, स्वसंज्ञया विधीयमानौ इक एव स्थाने वेदितव्यौ इति सूत्रस्य अर्थः। इत्युक्ते स्वसंज्ञया यत्र विधानं भवति तदा तदा इक् परिभाषा उपतिष्ठते इत्यर्थः। यत्र स्वसंज्ञया शिष्यमाणौ इकः एव स्थाने वेदितव्यं नान्यत्र इत्यर्थः। दृश्यते वा सर्वेभ्यः? आं महोदय। आम्।
परिभाषेयं स्थाननियमार्थः अनियमप्रसङ्गे नियमो विधीयते वृद्धिगणौ स्वसंज्ञया विशिष्यमाणौ स्वसंज्ञया विधीयमानौ इक एव स्थाने वेदितव्यौ इक एव स्थाने वेदितव्यौ नान्यत्र इति अस्य वृत्तेरर्थः। इदानीम् अग्रे किमस्ति? तत्र वक्ष्यति इत्युक्त्वा उक्तम्। किमुक्तं? वक्ष्यति सार्वधातुक आर्धधातुकयोः अङ्गस्य गुणः। सार्वधातुक आर्धधातुकयोः इति सूत्रम्। अङ्गस्य गुणो भवति इति अनुवृत्तिः। तत्र इयं परिभाषा उपतिष्ठते। स इक एव स्थाने वेदितव्यः। अनिकानाम् अनिगन्तस्य अङ्गस्य गुणो न भवति इति अर्थः। नियमः किं करोति? व्यावर्तयति। एतेषाम् एव भवति अन्येषां न इति। अतः नियमेन अनिगन्तस्य अङ्गस्य व्यावर्तिर्भवति, इगन्तस्य अङ्गस्य गुणसिद्धिर्भवति। अवगतं स्यात्। अवगतं वा? आं महोदय। इदानीं वृद्धेः वाक्यानि दर्शयति। वृद्धेः कल्वपि अकार्षीत् अहार्षीत् अचैषीत् अनैषीत् अलावीत् अस्तावीत् इति स्थितिवृद्धिः परस्मैपदेषु इति सूत्रमधिकृत्य उच्यते। अत्र परस्मैपदपरे सिचिपरे अङ्गस्य वृद्धिर्भवति इत्युक्तम्। अङ्गस्य कस्य? इको गुणवृद्धिः उपतिष्ठते। इकः इगन्तस्य अङ्गस्य वृद्धिर्भवति इति सूत्रार्थः सिद्ध्यति। तेन इगन्तानां वृद्धिर्भवति, अनिगन्तानां वृद्धिः नैव भवति। अवगतं वा? इदानीं परिभाषायाः प्रवृत्तौ लिङ्गम् आदौ प्रदर्शितमेव तत् पुनः दर्शयति। स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ इति पूर्वमेव उक्तम्। वृद्धिगणौ स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ इति पूर्वमेव उक्तं। तं वाक्यमेव अथवा तद्वाक्यमेव स्फुटीकरोति। इदानीं तदेव वाक्यं स्फुटीकरोति। किमिति? गुणवृद्धिः स्वसंज्ञया विधीयेते, तत्र इकः इति एतत् उपस्थितं द्रष्टव्यम्। इकः इति एतत् उपस्थितम्। इकः इति षष्ठ्यन्तं पदम् एतद् उपस्थितं द्रष्टव्यम्। किं कृतं भवति? यत्र यत्र गुणो भवति इति उच्यते, यत्र यत्र वृद्धिर्भवति इति उच्यते, तत्र तत्र यत्र स्थानीय सम्यक् न निर्दिष्टश्चेत् तत्र तत्र इदं सूत्रं गच्छति। इको गुणवृद्धिः इति सूत्रं गच्छति। तत्र इकः इति एकं षष्ठ्यन्तं पदम् उपस्थापयति। इकः इति एतत् उपस्थितं द्रष्टव्यं। किं कृतं भवति? द्वितीया षष्ठी प्रादुर्भाव्यते। द्वितीया षष्ठिः प्रादुर्भाव्यते इत्युक्ते एका षष्ठी अङ्गस्य भवति इति उक्तमेव। अङ्गस्य इति उक्तस्य अनन्तरं इकः इति एकं द्वितीयमपि पदं तत्र उपस्थितं भवति। अवगम्यते वा? तेन किं कृतं भवति? इदानीम् एकं पदं तावत् अङ्गस्य इति अस्त्येव षष्ठ्यन्तं पदं, द्वितीयं पदमपि इकः इति उपस्थितं भवति। तेन किं किं कृतं भवति? विशेषविशेषणभावः कर्तुं शक्यते। अङ्गस्य इकः गुणः अथवा अङ्गस्य इकः वृद्धिः इति। कुत्र कुत्र सामानाधिकरण्येन सम्बन्धः स्थापयितुं शक्यते चेत् तत्र सामानाधिकरण्येन सम्बन्धः इग्रूपस्य अङ्गस्य इति। यत्र व्यधिकरणरूपेण सम्बन्धः शक्यते कर्तुं तत्र इगवयवभूतस्य इकः अङ्गस्य अवयवभूतस्य इकः इति। पश्यामः कथमिति। इदानीं मिदेर्गुणः इति एकं सूत्रं वर्तते, दृष्टं स्यात् सर्वैः। मिदेर्गुणः कुत्र अस्ति? सप्तमाध्यायस्य तृतीये पादे अस्ति। सर्वे एकवारं पश्यन्तु। मिदेर्गुणः इति
लब्धं वा? सप्तमाध्यायस्य तृतीये पादे अष्टाध्यायी मध्ये पश्यन्तु एकवारं। आं महोदय। मिदेः मिदेः 7482 4 मध्ये अस्ति वा? 3 मध्ये अस्ति। क्षम्यतां 3 क्षम्यतां महोदय। सप्तमाध्यायस्य तृतीये पादे 82 द्विशैततमं सूत्रं। तत्र मिदेः अङ्गस्य गुणो भवति इति उच्यते। इदानीं मिदेः अङ्गस्य गुणः, इदानीं मिदेः इत्यत्र एका षष्ठी वर्तते वा? आम्। मिदेः इत्यत्र एका षष्ठी वर्तते। अङ्गस्य इत्यपि वर्तते, अत्र अनुवृत्तिः अङ्गस्य इति पदस्यापि वर्तते। इदानीं मिदेः इत्यत्र एका षष्ठी, अङ्गस्य इत्यपि एका षष्ठी। अत्र अनयोः पदयोः मध्ये कः सम्बन्धः? कीदृशः सम्बन्धः? कथं भवति? समानाधिकरणं। सत्यं। कीदृशस्य अङ्गस्य? मिद्रूपस्य अङ्गस्य इति एवं विशेषणं खलु? मिद्रूपस्य अङ्गस्य किं भवति? गुणो भवति इति। तत्र मिदेः इति एका षष्ठी, अङ्गस्य इति एका षष्ठी, अनयोर्मध्ये षष्ठी सम्बन्धं सूचयति खलु? षष्ठी विभक्तिः सम्बन्धं सूचयति। मम पुस्तकं, रामस्य वस्त्रम्, एवं सर्वत्र यत्र यत्र षष्ठी श्रूयते तत्र सर्वत्र सम्बन्धस्य बोधः भवति। अत्र कीदृशः सम्बन्धः इति चेत् समानाधिकरणः सम्बन्धः, समानः अधिकरणम्। अधिकरणं यदस्ति तत् समानं वर्तते। मिद्भिन्नम् अथवा मिदभिन्नम् अङ्गम् इति। यद् अङ्गमस्ति तदेव मिदस्ति, यद् मिदस्ति तदेव अङ्गमस्ति इति। यत् मिदस्ति, मित् इति यद् रूपमस्ति स्वरूपं, तदेव अङ्गमपि। यद् अङ्गं तदेव मिद्रूपम् इति। अनयोर्मध्ये किमपि अधिकं न्यूनं किमपि नास्ति, समानम्। अतः समानाधिकरणम् इति सामानाधिकरण्येन अत्र षष्ठी व्याख्येया। इदानीं मिदेः अङ्गस्य गुणो भवति इति उक्ते किं भवति? कुत्र गुणः? मकारस्य वा, इकारस्य वा, दकारस्य वा? षष्ठी श्रवणमात्रेण अलोन्त्यपरिभाषा उपतिष्ठते खलु? अलोन्त्यस्य इति। यत्र यत्र आदेशः विधीयते अन्त्यस्य स्थाने भवति आदेशः इति कृत्वा इदानीं गुणरूपः आदेशः विधीयते। षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति उच्यते अलोन्त्यस्य इति सूत्रस्य अर्थः। यत्र यत्र आदेशः विधीयते, गुणरूपः आदेशः विधीयते, इदानीं कस्य स्यात्? षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति दकारस्य आदेशः प्रवर्तते। इष्टं नास्ति। मिद् इति दकारस्य गुणः भवति इति अलोन्त्यपरिभाषायाः सञ्चारेण दोषः आपद्यते। दोषनिवारणार्थं गुणशब्दद्वारा अत्र गुणस्य विधानम् अस्ति इति कारणेन अलोन्त्यपरिभाषां नाम समृद्ध्य इदानीम् इक्परिभाषा प्रवर्तते। अलोन्त्यपरिभाषा अत्र नैव प्रवर्तते। इक्परिभाषा तां परिभाषां बाधते। अत्र भवतः किमपि कार्यं नास्ति, अहं गच्छामि इति कृत्वा इक्परिभाषा अलोन्त्यपरिभाषाम् अवरुद्ध्य इयं परिभाषा इक्परिभाषा तत्र उपस्थिता भवति। किं करोति इक्परिभाषा? इकः इति एतत् उपस्थितं द्रष्टव्यम्। एकम् इकः इति एकं पदं तत्र उपस्थापयति। इकः इति एकं पदम् उपस्थापयति। इकः इति एकं पदम् उपस्थापयति। किं कृतं भवति तेन? द्वितीया षष्टिः प्रादुर्भाव्यते। मिदेः अङ्गस्य इकः इति पदत्रयं वर्तते। मिदेः अङ्गस्य इति। मिदेः अङ्गस्य इत्यत्र किं विशेषणं, किं विशेष्यं? मिदेः विशेषणं। मिदेः इति विशेष्यं। मिदेः इति विशेष्यं। अङ्गम् इति समानं विशेषणम्। अङ्गं विशेषणं भवति। कीदृशस्य मिदेः? अङ्ग इति संज्ञकस्य मिदेः। अङ्ग इति संज्ञकस्य मिदेः किं भवति? गुणो भवति। इदानीम् अङ्गस्य मिदेः इत्यत्र समानाधिकरण्येन षष्ठी। अङ्गस्य इत्यत्र या षष्ठी सा समानाधिकरण्येन मिद् इत्यस्मिन् पदेन
अन्वयं लभति। इदानीं मिदेः इत्यत्र एका षष्ठी पुनः वर्तते। सा षष्ठी कमर्थं प्रतिपादयति? मिद् इति रूपस्य शब्दस्य इति वा? अवयवार्थे षष्ठी तत्र। अस्तु। मिदङ्गस्य मिदभिन्नस्य अङ्गस्य किं भवति? अवयवभूतस्य इकः इति। अङ्गस्य कीदृशस्य अङ्गस्य? मिदेः अङ्गस्य। मिदेः अङ्गस्य गुणः भवति। इदानीं मिदेः इत्यत्र एका षष्ठी वर्तते। तस्याः षष्ठेः कः अर्थः इति चेत् अवयवस्य। मिदेः अवयवस्य इदानीम् इकः योजयन्तु। मिदेः अवयवस्य इकः, अङ्गस्य मिदेः इकः। एकं पुस्तकं लेखनी अस्ति चेत् एकस्मिन् पत्रे लिखन्तु एवम् अङ्गस्य इति आदौ लिखन्तु। अङ्गस्य इति लिखन्तु। अङ्गस्य इत्यस्य अनन्तरं मिदेः इति लिखन्तु। मिदेः इत्यस्य अनन्तरम् इकः इति लिखन्तु। लिखितं वा? आम्। आदौ अङ्गस्य, तदनन्तरं मिदेः, तदनन्तरम् इकः। एतेषां त्रयाणां पदानां अधस्तात् षष्ठीविभक्तिः इति सूचयन्ति। 6 अङ्गस्य इत्यत्रापि षष्ठीविभक्तिः, मिदेः इत्यत्रापि षष्ठीविभक्तिः, इकः इत्यत्रापि षष्ठीविभक्तिः। अवगतं वा? इदानीम् अङ्गस्य प्लस् मिदेः अनयोर्मध्ये, अङ्गस्य मिदेः अनयोर्मध्ये एका षष्ठी वर्तते वा? अङ्गस्य इत्यत्र एका षष्ठी। तस्याः षष्ठेः कः अर्थः? विशेषविशेषणभावसम्बन्धः अर्थः। अङ्गस्य प्लस् मिदेः अनयोर्मध्ये या षष्ठी वर्तते सा सम्बन्धं द्योतयति। कीदृशं सम्बन्धं द्योतयति इति चेत् विशेषविशेषणभावसम्बन्धं द्योतयति। अवगतं वा? इदानीं मिदेः इकः इति अनयोर्मध्ये एका षष्ठी वर्तते। मिदेः इत्यत्र एका षष्ठी वर्तते खलु? अङ्गस्य इति या षष्ठी, सा षष्ठी सम्बन्धं द्योतयति, सामानाधिकरण्यं सम्बन्धं, विशेषविशेषणभावसम्बन्धं। तदनन्तरं मिदेः इत्यत्र एका षष्ठी वर्तते। अवयव अवयविभावसम्बन्धं द्योतयति। मिदेः अवयवस्य इति। इदानीं मिदेः प्लस् इकः अनयोर्मध्ये एका षष्ठी, मिदेः इत्यत्र एका षष्ठी वर्तते। सा षष्ठी कमर्थं द्योतयति इति चेत् अवयवम् अर्थं द्योतयति। अवयवरूपम् अर्थं द्योतयति। मिदवयवस्य इक्। इकः इत्यत्र एका षष्ठी पुनः वर्तते खलु? अन्ते लास्ट्। तस्य इकः इत्यस्य षष्ठेः कः अर्थः? स्थाने अर्थः। इकः स्थाने। अवगतं वा? अङ्गस्य मिदेः अनयोर्मध्ये या षष्ठी वर्तते, अङ्गस्य इत्यत्र या षष्ठी विशेषविशेषणभावसम्बन्धं द्योतयति। मिदेः इत्यत्र या षष्ठी सा अवयव अवयविभावम् अर्थं द्योतयति। इकः इत्यत्र या षष्ठी सा षष्ठी स्थानषष्ठी वर्तते। स्थाने षष्ठी। मिदेः अङ्गस्य, मिदरूपस्य अङ्गस्य अवयवस्य इकः स्थाने गुणो भवति इति अर्थः। अवगतं वा? अवगतं वा? अवगतम्। यत्र किमर्थम् एवं कृतं? किमर्थम् अत्र अवयवी अवयवभावे सम्बन्धे षष्ठी द्योतिता इति चेत्, इदानीम् इगन्तम् अङ्गं सम्पद्यते वा? इग्रूपम् अङ्गम् इति सामानाधिकरणेन वक्तुं शक्यते वा? मिद् इति धातुः, मिद् इति धातुः तादृशस्य अङ्गस्य इदानीं मिद् इति दकारान्तस्य इगन्तम् अङ्गम् इति वक्तुं शक्यते वा? न शक्यते।
न शक्यते। अतः अत्र अवयव अवयवभाव सम्बन्धे व्याख्यानं कृतं। यत्र अवकाशः विद्यते पश्यामः कुत्र सार्वधातुक आर्धधातुकयोः इति सूत्रं पश्यामः। सार्वधातुक आर्धधातुकयोः इति सूत्रं पश्यामः। किं किमस्ति? अङ्गस्य इति अस्ति। अङ्गस्य इति अस्ति षष्ठी। तत्र अन्यत् किमपि षष्ठ्यन्तं पदं नास्ति। अन्यत् किमपि षष्ठ्यन्तं पदं नास्ति। अङ्गस्य इति एकमेव पदम् अनुवर्तते। सार्वधातुक आर्धधातुकयोः परयोः अङ्गस्य गुणः भवति इति उच्यते। इदानीं कस्य अङ्गस्य? इकः अङ्गस्य। इकः अङ्गस्य। इदानीम् इकः इति एकं पदं तत्र उपस्थितं भवति। इदानीं लिखन्तु, पुनः लिखन्तु। इकः प्लस् अङ्गस्य गुणः। इकः प्लस् अङ्गस्य गुणः। इदानीम् इकः अङ्गस्य इति एतद्वयं वर्तते। अनयोर्मध्ये कः सम्बन्धः? विशेषविशेषणभावसम्बन्धः। खलु? आदौ तावत् सामानाधिकरण्यं द्रष्टव्यम्। यदि सामानाधिकरण्यं न सम्भवति चेत् तदा वैयधिकरण्येन सम्बन्धः द्रष्टव्यः। आदौ तावत् क्रमः कः इति चेत् आदौ सामानाधिकरण्येन सम्बन्धं भवति वा, विशेषविशेषणभावसम्बन्धः आदौ सङ्गच्छते वा इति एकवारं पश्यन्तु। यदि विशेषविशेषणभावसम्बन्धः नैव सङ्घटते तर्हि तदा वैयधिकरण्येन अवयव अवयविभावसम्बन्धः अन्यः कश्चित् सम्बन्धः कल्पनीयो भवति अथवा अन्वेषणीयो भवति। इदानीम् इकः अङ्गस्य इत्यत्र विशेषविशेषणभावसम्बन्धः कर्तुं शक्यते वा? आम्, शक्यते। इग्रूपस्य अङ्गस्य अथवा इक् रूपस्य अङ्गस्य इति कर्तुं शक्यते। यदा इग् विशेषणं भवति, इग् इति विशेषणं कर्तुं शक्यते, तदा येन विधिः तदन्तस्य इति इदं सूत्रं प्रवर्तते खलु? केवलं तस्य अङ्गस्य येन विशेषणेन विधिः विधीयते तद्विशेषणं तस्य विशेष्यस्य अन्तावयवभूतं भवति इति अवगच्छन्तु इति। यस्मिन् अङ्गे इक् इति नास्ति तत्र व्यावृत्तिर्भवति। तत्र व्यावृत्तिर्भवति, तेषां व्यावर्तनं भवति। यस्य अङ्गस्य अन्ते इग् नास्ति तेषाम् अङ्गानां व्यावर्तनं भवति। यत्र अङ्गस्य अन्ते इग् वर्णः वर्तते तेषाम् अङ्गानां सङ्ग्रहो भवति। एवं विशेषणेन कीदृशम् अङ्गमिदम् इति चेत् इगन्तम् अङ्गम्। यत् अनिगन्तम् अङ्गं तत् अत्र विषयं न, तत् तेषाम् अत्र गुणप्रसक्तिर्नास्ति। यत् इगन्तम् अङ्गं भवति तस्य विशेषणम् अस्ति इति कारणेन तत्र गुणस्य प्रसक्तिर्भवति। इदानीम् एतत् सर्वं कथं सिद्ध्यति इति चेत् इकः इति एकं षष्ठ्यन्तं पदं पृथक् उपस्थितं भवति। यत्र सामानाधिकरण्येन सम्बन्धः शक्यते कर्तुं तत्र इगन्तस्य अङ्गस्य इति व्याख्यानं। यत्र सामानाधिकरण्येन सम्बन्धः न शक्यते कर्तुं मिदेः मृजि इत्यादिषु तत्र किं भवति? अङ्गावयवस्य इकः इति अवयव अवयविभावसम्बन्धे इकः इत्यस्य व्याख्यानं कर्तव्यम्। अवगतं वा? इकः इत्यत्र या षष्ठी सा तु स्थाने षष्ठी। अन्यत्र तस्मिन् सूत्रे या षष्ठी वर्तते सा षष्ठी अवयवभूतम् अर्थं द्योतयति। इदानीं मिदेर्गुणः इत्यत्र मिदेः इत्यत्र का षष्ठी? अवयव अवयविभावसम्बन्धे षष्ठी। मृजेर्वृद्धिः इति एकं सूत्रम्। मृजेः वृद्धिः इति एकं सूत्रम्। मृजेः अङ्गस्य वृद्धिर्भवति इति। मृजेः अङ्गस्य वृद्धिर्भवति। अङ्गस्य मृजेः इकः वृद्धिः इत्यर्थः। इदानीम् इक् परिभाषा तत्र उपस्थितं भवति।
मृजेः अङ्गस्य जकारस्य वृद्धिर्भवति वा इति चेत् न, इकः। इदानीं मृजेः इत्यत्र का षष्ठी? अवयव अवयव किमर्थम् अत्र अवयव अवयवे भावसम्बन्धे षष्ठी भवति? किमर्थम्? अत्र सामानात् अङ्गस्य अन्ते इक् नास्ति अतः। जकारः इग्वर्णः नास्ति। मृज् इति धातुः जकारः, तत्र जकारः इग्वर्णः नास्ति, अतः इग्रूपस्य अथवा इगन्तस्य मृजेः इति वक्तुं न शक्यते। अतः अत्र इकः इति यदस्ति तत् स्थानषष्ठी, परन्तु मृजेः इत्यत्र या षष्ठी सा षष्ठी स्थानषष्ठी नास्ति, परन्तु अवयव अवयविभावम् अर्थं द्योतयति। अवयवार्थे षष्ठी। मृजेरवयवस्य इकः इति। पुगन्तलघूपधस्य च इति एकं सूत्रं, प्रसिद्धं सूत्रं खलु। पुगन्तलघूपधस्य च को अर्थः? को अर्थः? पुक् अन्तस्य च सा च लघु उपधा यस्य अस्ति तस्य बुद्धिः, तस्य गुणो भवति। गुणो भवति। कदा भवति गुणः? परे सार्वधातुकार्धधातुकयोः अस्ति सत्यं सत्यं। सार्वधातुकार्धधातुकयोः परयोः पुगन्तस्य अङ्गस्य यस्य उपधायां यस्य उपधा लघु अस्ति तस्य अङ्गस्य गुणो भवति। इदानीं लघु उपधायाः अङ्गस्य कस्य स्थाने गुणो भवति? इकः स्थाने। इदानीम् उपधा इत्युच्यते। उपधा इत्यस्य को अर्थः? अलोन्त्यात् पूर्वमुपधा। अन्तिम अल् वर्णः यद् अन्ते वर्तते तस्मात् पूर्वो यो वर्णः अल् वर्णः तस्य उपधा इति संज्ञा। अलोन्त्यात् पूर्व उपधा। सः इग्वर्णः स्यात् खलु। यः उपधासंज्ञको वर्तते सः इग्वर्णः स्यात्। इदानीम् इग्वर्णः उपधाभूतः अन्ते अस्ति वा? अन्ते वक्तुं शक्यते वा? न। यतः उपधा इत्येव उच्यते। उपधा इति वचनात् अन्ते तस्य सम्भवः सर्वथा नास्ति। अत्र कः अर्थः उपधायाः इत्यस्य को अर्थः? अवयव अवयवी। अत्र उपधायाम् अवयवभूतस्य इकः अथवा उपधारूपस्य इकः स्थाने किं भवति? गुणो भवति। अवगतं वा? ऋच्छ इति धातुः। उच्यताम् महोदय, येन विधि तदन्तस्य उस सूत्र के अनुसार जो विधि है वो अंतिम वर्ण में वो विधि उस विशेषण को अगर कोई विशेषण के द्वारा कोई भी विधान कर रहे हो, हम किसी को कुछ विधान कर रहे हो, वो विशेषण कहाँ पर देखनी चाहिए? उस विशेष के आदि में या मध्य में या अंत में, कहाँ? तो वो सूत्र कहता है उस विशेषण को आप अंत में देखें। अगर कोई ई ऐसे विशेषण करके कोई विशेषण पद है ई, तो उस ई को कहाँ पर देखना है? उस विशेष के आदि में या उस विशेष के बीच में या उस विशेष के अंत में? तो सूत्र कहता है अंत में देखें। इकारांत, उकारांत, अकारांत ऐसे। येन विशेषणेन विधिः इति विधीयते तद् विशेषणं तस्य विशेषस्य अन्तावयवं स्यात् इति बोद्धव्यम्। अन्ते अस्ति वा न वा इति एवम्। अवगतं वा? अवगतं। मिदि मृजि पुगन्त लघूपध ऋच्छि दृशि क्षिप्र क्षुद्र येषु क्षुद्रेषु किं भवति? अंगेन इग् विशेष्यते। अंगेन इग् विशेष्यते इत्युक्ते को अर्थः? किं विशेषणं किं विशेष्यम्? विशेषणं पदं किम्? अंगेन इग् विशेष्यते। अंगद्वारा इक् इत्यस्य विशेषणं क्रियते इत्यर्थः। अंगस्य इकः इत्युक्ते अंगस्य इति विशेषणम्, इकः इति विशेष्यम्। अंगस्य इति विशेषणम्,
इकः इति विशेष्यम् इकः गुणो भवति इक् इति विशेष्यमस्ति अङ्गम् इति यदस्ति तत् विशेषणं भवति अङ्गविशिष्टस्य इकः अङ्गविशिष्टस्य इकः इति कथं शक्यते इति चेत् अङ्गावयवस्य इकः इति वक्तुं शक्यते येषु मिदि मृजि पुगन्त लघुपथ ऋच्छि दृशि क्षिप्र क्षुद्रेषु अङ्गेन इग् विशेष्यते अङ्गेन इत्युक्ते को अर्थः अङ्गस्य इति पदं वर्तते इत्यर्थः तत्र अत्र अङ्गमङ्गम अङ्गस्य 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 इति सर्वेषु सूत्रेषु अङ्गस्य इति पदम् अनुवर्तते अङ्गस्य मिदि अङ्गस्य मिदेः अङ्गस्य मृजेः इति तत्र सामानाधिकरणेन सम्बन्धः विशेषणविशेषभावसम्बन्धः स्थापितः एव खलु अङ्गं भिन्नं नास्ति मिदेः भिन्नं नास्ति मिद् अङ्गम् एतदुभयं समानमेव एकमेव वस्तु इदानीम् अङ्गेन इत्युक्ते अङ्गस्य मिदेः इति अनयोः पदयोः एताभ्यां पदाभ्यां किं भवति इग् विशेषणम् एतद् पदद्वयं विशेषणं कस्य इकः इत्यस्य तेन किं भवति तेन किं भवति मिदेः इकः इत्यस्य को अर्थः मिदवयवभूतस्य इकः इत्यर्थः मृजेः इकः इत्यस्य को अर्थः अवयवभूतस्य इकः इति अवगतं वा अवगतम् एतेषु अङ्गेन इग् विशेष्यते एतेषु सूत्रेषु अङ्गेन इग् विशेष्यते तेन अङ्गस्य इति पदं विशेषणम् इक् इति पदं विशेष्यम् अङ्गविशिष्टम् इक् अङ्ग इति विशिष्टम् अङ्ग इति संज्ञकम् इग् यदस्ति तस्य इकः गुणो भवति इदानीम् अङ्गं मिद् तस्य इकः तदवयवभूतस्य इकः मिद् इत्यत्र इकारस्य गुणो भवति मेद्यति मार्ष्टि इत्यादि सर्वं सिद्धं भवति इदानीम् एवमेव जुसि च सार्वधातुक अर्धधातुकयोः सिचविर्धिपरस्मैपदेषु एतेषु किं भवति इका अङ्गं विशेष्यते इदानीम् इकः इति विशेषणम् अङ्गस्य इति विशेष्यम् इका अङ्गं विशेष्यते इक् इति यत् पदम् अस्ति इकः इति एतत् पदं तद् विशेषणम् अङ्गम् इति विशेष्यम् इदानीम् इकः इति पदं विशेषणं तदन्तस्य संज्ञा स्यात् येन विधिस्तदन्तस्य तेन किं भवति इगन्तम् अङ्गम् इगन्तस्य अङ्गस्य गुणो भवति अवगतं वा अवगतं सूत्रं पश्यामि जुसि च इति एकं सूत्रं जुसि परतः गुणो भवति इति उच्यते उदाहरणम् अभिभयोः इति आफ्टर मिदेर गुणः इमीडिएटली जुसि च 83 मिदेर गुणः तदनन्तरं जुसि च जुसि परतः गुणो भवति इति उच्यते जुस्परतः गुणो भवति कुत्र भवति इगन्तस्य अङ्गस्य गुणो भवति इगन्तम् अङ्गं कुत्रापि लभ्यते वा जुसि परतः इति चेत् तत्र लभ्यते कुत्र जुहोत्यादिषु लभ्यते अभिभयुः इभीभये इति धातुः जुसादेशः कुत्र भवति झेः जुस् झेर्जुस् कुत्र भवति झेर्जुस् भवति विधिलिङ्गे विधिलिङ्ग लकारे ओन्ली इन जुहोत्यादिगण विधिलिङ्ग लकारे अपि भवति एवमेव अन्यत्रापि भवति अन्यत्रापि भवति अकार्षीत् अकारिष्टाम् अकार्षुः लिङ्ग लकारे वा लुङ् लकारे अपि अस्ति लुङ् लकारे अपि जुस् अस्ति वा न वा अकार्षीत् अकार्ष्टाम् अकार्षुः तत्रापि जुस् अस्ति परन्तु तस्मिन् जुसि परतः इगन्तं लभ्यते वा अकार्षुः इत्यत्र सर्वत्र तत्र सिचु व्यवधायकं भवति खलु
इगन्तं सर्वथा तत्र न लभ्यते एव। इदानीं जुसि परतः यद् इगन्तं लुङ्लकारे अपि जुसादेशः अस्ति, लुङ्लकारे अपि जुसादेशः अस्ति, परन्तु तस्मिन् लुङ्लकारे मध्ये सर्वदा सिच् प्रत्ययः उपस्थितः भवति इति कारणेन किं न भवति, गुणस्य प्रसक्तिर्नैव भवति। तर्हि कुत्र स्यात् इति चेत् अभिभयोः इत्यादिषु जौहोत्यादिकेषु धातुषु अयं प्रयोगः अभिभयोः इति। इभिभये इति धातुः। कोऽयं लकारः? हरि प्लस जूस उधर भी आता है। हरि प्लस जूस ना, जस हरि के साथ जस विभक्ति। सुबन्ते जस, तिङन्ते जुस। अच्छा जस, ओके ओके, मया अपि भ्रमः जातः। बिभेति इति अबिभयोः इत्यत्र धातुः अस्ति। कोऽयं नाम धातुः कः? इभिभये इति धातुः। लकारः कः? अभिभयोः। कोऽयं लकारः? लकारः ओ लगा है। अकारः आदौ श्रूयते इत्युक्ते लुङ् लकारस्य लुङ् लकारः स्यात्, लङ् लकारः स्यात्, लुङ् लकारस्य लुङ् लङ् लृङ्षु अट् उदात्तः। लुङ् लङ् लृङ्, लृङ् इति नास्ति, सर्वथा नास्ति लृङ्। अथवा लङ् स्यात् अथवा लुङ् स्यात्। द्वित्वम् अस्ति अत्र। भी इति द्विर्वचनम् अस्ति। द्विर्वचनं लुङ् लकारे भवति वा? लुङ् लकारे द्विर्वचनं भवति वा? भवति। जुहोत्यादिगणे पठितः अयं धातुः। जुहोत्यादिगणे द्विर्वचनं कुत्र कुत्र भवति? सार्वधातुकलकारे। सार्वधातुकलकारेषु भवति। सार्वधातुकलकारः कः? लङ् लकारः। शप् भवति, यत्र शप् भवति। शप् भवति। लट् लङ् लोट् विधिलिङ्। लट् लोट् लङ् विधिलिङ्, येषु लकारेषु शप् इति प्रत्ययः भवति। शप् प्रत्ययस्य जुहोत्यादिभ्यः श्लुः इति लुक् भवति, श्लु भवति। तदनन्तरं श्लौ इति दुर्वचनं भवति। इदानीं भी इति दुर्वचनं श्रूयते। अडागमश्च अस्ति। अडागमः अस्ति अतः अथवा लङ् लकारः स्यात् अथवा लुङ् लकारः स्यात्। लुङ् लकारे द्विर्वचनं भवति वा? आम्, यङ् लुक् एण्ड् लुङ् इत्यत्र द्विवचनं भवति। लुङ् लकारे द्विर्वचनं भवति वा? न भवति। लुङ् लकारे द्विर्वचनं न भवति। केवलं सार्वधातुके। सार्वधातुकप्रत्ययः लुङ् लकारे भवति वा? न भवति। न लुङ् लकारे कः विकरणप्रत्ययः कः? श्ली लुङि चलेः सिच् प्रत्यय। सिच् प्रत्ययः सार्वधातुकः नास्ति खलु? सार्वधातुकप्रत्ययः नास्ति, अतः अयं सार्वधातुकलकारः नास्ति। एवं च सिच् प्रत्ययस्य श्लु इति लुक् अदर्शनं नैव भवति। अतः अयं कः लकारः? लङ् लकारः। लङ् लकारे जुस् आदेशः, झि प्रत्ययः, अडागमः, भी इति दुर्वचनं, शप् इति प्रत्ययः, तस्य अदर्शनं। तदनन्तरं झि इति बहुवचनं, प्रथमपुरुषस्य बहुवचनं झि। तस्य झि इत्यस्य किं भवति? जुस् आदेशः। कस्मात् सूत्रात् भवति? झेर्जुस् कस्य लकारस्य विधीयते? विधिलिङ् लकारस्य विधीयते। इदं विधिलिङ् नास्ति। सूत्रस्य कः अर्थः? सिच् इत्यस्य अनन्तरम् अभ्यस्तसंज्ञकादनन्तरं विद् इति धातोरनन्तरं किं भवति? झेः जुसादेशो भवति। सिच् अभ्यस्तविधिभ्यः। सिच् अस्ति वा? अत्र सिच् अस्ति वा? नास्ति। अभ्यस्तसंज्ञकः अस्ति वा? कथम् अभ्यस्तं? सार्वधातुकं। दुर्वचनमस्ति,
उभे प्रथम अभ्यस्तम। उभे अभ्यस्त उभे उभे उभ्यभ्यस्तम् अभ्यस्तम। हाँ, भी इति दुर्वचनं जातं, श्लौ इति सूत्रेण दुर्वचनं जातं। दुर्वचने जाते उभयोः अभ्यस्तम् इति संज्ञा, उभे अभ्यस्तम्। इदानीम् अभ्यस्तसंज्ञकः अस्ति भी इति। अभ्यस्तसंज्ञकाद् उत्तरस्य झेः किं भवति? जुस् आदेशः भवति। जातं वा? लिखन्तु, कृपया लिखन्तु, नो चेत् विस्मर्यते। मया न लिखितं, भवद्भिः एव कार्यम् इति कृत्वा। नंतर अभ्यस्त के बाद के जुस को जी को जुस आदेश होता है। हाँ, अभ्यस्त संज्ञक जो है भी है, तो उसके अनंतर जो जी है उसको जुस ये आदेश हो जाता है। तो ये लकार जो है, ये अभ्यस्त संज्ञक जो जी है वो हमेशा हमें सार्वधातुक लकारों में ही संभव है। सिच तो कह दिया तो वो लुंग लकार के विषय में सिच, और अभ्यस्त ये सार्वधातुक लकार के विषय में। और विद धातु, ये शुद्ध विद धातु वैसे के वैसे ही पढ़ दिया हमने। तो उसके बाद क्या हुआ? अस्य अनन्तरं किं भवति? भी जुस्, भी जुस्। इदानीं जुसि परतः गुणो भवति। कस्य गुणो भवति? बकारस्य वा, अकारस्य वा, इकारस्य वा, कस्य? इगन्तस्य अङ्गस्य गुणो भवति। जुसि परतः इगन्तस्य अङ्गस्य गुणो भवति। इदानीम् अङ्गस्य इति विशेष्यम्, इक् इति विशेषणम्। इक् इति विशेषणम्, अङ्गस्य इति विशेष्यम्। कीदृशस्य अङ्गस्य गुणो भवति? इग्विशिष्टस्य अङ्गस्य। इग्विशिष्टम् इत्युक्ते कथम् इति चेत् इगन्तम् अङ्गम् यदस्ति तस्य अङ्गस्य अन्त्यस्य स्थाने किं भवति? गुणो भवति। इदानीं भी भे इति भवति। भी भे उस् अयादेशः अभिभयोः। अस्ति वा? अवगतं वा? आम् आम्। अभिभे उस्। अयादेशं कुर्वन्तु। अभिभै उस् अभिभयोः। अवगतं वा? आम्। एवं च यत्र यत्र इदमेव अत्र द्वितीया षष्ठी इकः इति द्वितीयया षष्ठ्या किं क्रियते? अङ्गेन इग् विशेष्यते। अङ्गेन इग् विशेष्यते। वृत्तौ अस्ति वा एवम्? अत्र पश्यन्तु। विधि मृजि पुगन्त लघुपध रिच्छि दृशि क्षिप्र क्षुद्रेषु अङ्गेन इग् विशेष्यते। अङ्गेन इक् इत्यस्य विशेषणं क्रियते। इक् इति तदा विशेष्यं भवति, अङ्गम् इति विशेषणं भवति। अङ्गविशिष्टस्य इकः अर्थात् अङ्गावयवस्य इकः इत्यर्थः। अङ्गावयवभूतस्य इकः स्थाने किं भवति? गुणो भवति अथवा वृद्धिर्भवति यत्किमपि भवति। इका अङ्गं विशेष्यते। कुत्र इका अङ्गं विशेष्यते? जुसि सार्वधातकादि गुणेषु इका अङ्गं विशेष्यते इति अन्तिमं पदम्। जुसि सार्वधातुकादि, जुसि गुणः सार्वधातुक अर्धातुकयोः इति गुणः इत्यादिषु किं भवति? इका अङ्गं विशेष्यते। इक् इति पदेन अङ्गम् इत्यस्य विशेषणम्। इक् इति पदम् अङ्गम् इत्यस्य विशेषणं भवति। इक् विशेषणम् अङ्गं विशेष्यं, तदा इग्विशिष्टम् अङ्गम् इत्यर्थः। इग्विशिष्टम् अङ्गम् इत्यस्य को अर्थः? इगन्तम् अङ्गम् इत्यर्थः। येन विधिः तदन्तस्य। अवगतं वा? हरि ओम्, श्रूयते वा? आम् आम् श्रूयते महोदय। येन विधि तदन्तस्य कृपया
थोड़ा स्पष्ट इदानीं करेंगे। विशेषणं नाम यद् विशेषणम् अस्ति तद् विशेषस्य कुत्र स्यात्, कुत्र विशेषयति, नाम किं विशेषयति? इदानीम् अन्तः। अङ्गम् इति अस्ति, अङ्गम् इति अस्ति, इक् इति आम्। च तस्य विशेषणम्। इदानीम् अङ्गम् इत्यस्य विशेष्यस्य इक् इति पदं विशेषकम् अथवा विशेषणम्। आम्। इदानीम् इक् इति पदं यदस्ति तद् विशेषणमस्ति, विशेष्यं पदम् अङ्गम् इति अस्ति। एवं स्थिते इदम् इक् इति पदम् अङ्गस्य कुत्र पश्यति, नाम अङ्गस्य आदौ इक् अस्ति इति विशेषयति वा, अथवा अङ्गस्य मध्ये इक् अस्ति इति विशेषयति वा, अथवा अङ्गस्य अन्ते इक् अस्ति इति विशेषयति वा? अन्ते। येन विधिः तदन्तस्य इति सूत्रं प्रविशति। इदानीं विशेषणमस्ति, विशेष्यस्य कुत्र भवति इति चेत् अन्तविशेषको भवति इति बुध्यताम्। विशेषणं तदन्तस्य भवति, आदेः नास्ति, मध्यस्य नास्ति, अपितु अन्तस्य। येन विशेषणेन विधिर्विधीयते तद्विशेषणं तस्य अन्तस्य विशेषकं भवति, अन्तं विशेषयति। तदन्तम् अन्ते यदवयवमस्ति, अवयवभूतं वर्णम् अस्ति, तम् अलं पश्यन्तु एवम् इति। इदानीम् इक् अन्ते अस्ति इति बुध्यताम्। आदौ यदि इग् अस्ति चेत् तर्हि इदं सूत्रं न गच्छति। इदानीम् इट इति धातुः, इट इति धातुः। इदानीम् इट इति धातुम् इगन्तम् अङ्गम् इति वक्तुं शक्यते वा? न। कुतः? इट् इकारः आदौ वर्तते, आदौ अस्ति। इदानीम् इट् इति धातु मध्ये इकारः अस्ति, परन्तु इक् इति विशेषणम् इदानीम् इट् इति धातोः कर्तुं न शक्यते। कुतः? टकारः अन्ते वर्तते, इकारः आदौ वर्तते। इगन्तम् इट् इति अङ्गम् इति वक्तुं न शक्यते। अवगतं वा? यदि विपरीतं स्यात्, इदानीं विपरीतं स्यात्, अङ्गम् इति पदमेव विशेषणम्, इक् इति पदं विशेष्यम्, इक् इति पदं विशेष्यम्, अङ्गविशिष्टम् इक्, अङ्गम् इति इक् इत्यस्य विशेषणम्। इदानीम् अङ्गम् इति वर्णरूपमस्ति वा? अङ्गम् इक् इति तु वर्णरूपम्, इक् इति तु वर्णरूपम्, अङ्गम् इति वर्णरूपमस्ति वा? नास्ति। तत्तु समुदायरूपं, क्वचित् अवयवरूपं किमपि भवति, तद् नियमेन एकमेव भवति इति वक्तुं न शक्यते। क्वचित् समुदायरूपं भवति, क्वचित् अवयवरूपं भवति एवम्। इदानीम् अङ्ग इति विशेषणम् अस्ति, अङ्गविशिष्टम् इक् इति विशेषणम्, इक् इति विशेष्यम्, अङ्गम् इति विशेषणं। अङ्गविशिष्टस्य इकः गुणो भवति, अङ्गविशिष्टस्य इकः गुणो भवति। इदानीम् अङ्गस्य इत्यत्र षष्ठी कमर्थं बोधयति इत्युक्ते अवयव अवयवसम्बन्धं बोधयति। अङ्गावयवस्य इकः इत्येव कर्तुं शक्यते, अन्यत् किमपि विशेषणं कर्तुं न शक्यते। अवगतं वा? इक् इति यदा विशेष्यम्, अङ्गम् इति विशेषणं, तदा अङ्गस्य इत्यत्र षष्ठी अवयवषष्ठी। अङ्गस्य इति यदा विशेष्यम्, इक् इति विशेषणं, तदा अङ्गस्य इत्यत्र या षष्ठी सा स्थाने षष्ठी। अवगतं वा? स्पष्टं वा? एतत् सर्वम् अत्र सूत्रस्य व्याख्यानं कृतम्। इदानीं काशिकावृत्तेः मुख्यं स्वरूपम् आगतं, किं? दलप्रयोजनम्। इदानीं यदि अस्मिन् सूत्रे इदम् एकं पदं न स्यात् तर्हि किं स्यात्? एतद् अस्यैव ग्रन्थस्य वैशिष्ट्यम्, अन्येषु ग्रन्थेषु इदं वैशिष्ट्यं नास्ति। वृत्तिग्रन्थं यदस्ति, वृत्तिग्रन्थाः ये सन्ति, तत्र काशिकावृत्तेः इदम् अत्यन्तं वैशिष्ट्यं किम् इति चेत् दलप्रयोजनं दीयते। यदि इदं दलं, यदि एकं सूत्रं पुष्पम् इति मन्यामहे, तत्र एकैकं पदं तस्य दलं भवति खलु। यदि एकं सूत्रं पुष्परूपेण
मन्यामहे पुष्परूपम् इदं सूत्रम् इति यदि मन्यामहे आम्। तत्र एकैकं पदं तस्य दलं भवति पेटल लाइक अ पेटल पेटल् भवति यदि इदम् एकं पदं न स्यात् सूत्रे तर्हि किं स्यात् so each and every petal is required to form a sutra which is like sutra is like rose or a flower okay यदि इदं पदं नास्ति चेत् तर्हि किं भवति इकः इति किम् इति पृच्छति यदि सूत्रे इकः इति पदं नास्ति किं सूत्रं भवति तदा गुणवृद्धि इति एव सूत्रम् if there is no word as ikah यदि ikah इति पदं नास्ति चेत् सूत्रे सूत्रं किम् अवशिष्टं भवति गुणवृद्धि इत्येव सूत्रम् कोऽपि अर्थः न स्यात् तस्य इत्युक्ते सूत्रे यदि इकः इति पदं नास्ति इकः इति पदस्य किं प्रयोजनम् इकः इति किम् इत्यस्य किं प्रयोजनम् इति अर्थः इकः इति पदस्य किं प्रयोजनं किमर्थम् इकः इति पदम् उपन्यस्यति सूत्रकारः किमर्थम् इकः इति पदं पठति इति किं प्रयोजनम् इकः इति किं प्रयोजनम् एवं वा काशिका मध्ये सर्वत्र एतदस्ति इति किं सर्वत्र अस्ति अधुना स्पष्टं जातम् एकैकस्यापि सूत्रस्य एवं चिन्तनं क्रियते अत्र काशिका मध्ये एव कौमुदी मध्ये एवं नास्ति कौमुदी मध्ये तथा नास्ति क्वचित् क्वचित् दृश्यते परन्तु सर्वत्र नास्ति परन्तु काशिकावृत्तु मध्ये सर्वत्र अस्ति एवम् एकैकस्यापि सूत्रस्य दलप्रयोजनानि दीयन्ते सूत्रे यदि इकः इति पदं नास्ति तर्हि सूत्रस्यैव प्रयोजनं नास्ति वस्तुतः यदि सूत्रं पश्यामः इकः इति पदं नास्ति चेत् केवलं गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति पदं किमपि नास्ति सूत्रे इकः इति पदं नास्ति तर्हि को अर्थः स्यात् सूत्रस्य गुणवृद्धि भवतः गुणवृद्धि शब्दाभ्यां यदि गुणवृद्धिः विधीयेते तत्र गुणवृद्धि भवतः इत्येव अर्थः तद् वक्तव्यं वा न तत् प्रथमद्वितीयसूत्रे अस्ति एव उक्तमेव गुणवृद्धि शब्दाभ्यां यदि गुणवृद्धिः विधीयेते तदा गुणवृद्धिः विधीयेते एव इत्येव अर्थः करणीयः अतः सूत्रस्यैव प्रयोजनं वक्तव्यं नाम इदम् इकः इति पदं यदि नास्ति चेत् तर्हि सूत्रस्यैव संस्थितिः नास्ति न्यासकारः वदति अत्र एकदेशद्वारेण एकदेश इत्युक्ते अवयवद्वारेण समुदायस्य पर्यनुयोगो वेदितव्यः समुदायस्य उपरि आक्षेपः क्रियते यदि एकं पदं नास्ति चेत् क्वचित् एवं भवति यदि एकं स्क्रू वा अथवा एकं नट् वा निष्कास्यते तर्हि तत् सम्पूर्णं यदस्ति तत् सर्वं पतति एवं किमपि क्वचित् जायिण्ट्स् भवति यत्र यदि एकस्य स्क्रू अथवा एकस्य नट् इत्यस्य यदि निष्कासनं क्रियते तर्हि तत् सर्वं पतति यत् स्थितम् अस्ति तत् सर्वं जायिण्ट् पतत्येव एवमेव अत्र यदि इकः इति एकं पदं नास्ति चेत् तर्हि सम्पूर्णं सूत्रमेव निष्प्रयोजकं भवति अवयवद्वारेण एकदेशद्वारेण समुदायस्यैव पर्यनुयोगः क्रियते यदि इकः इति एकं पदं नास्ति चेत् तर्हि किं किम् आपतति दोषाः कुत्र कुत्र भवन्ति इति इकः इति किम् इति शब्दस्य अर्थः इति वाक्यस्य अर्थः अवगतं वा इदानीं यदि इदं सूत्रं नास्ति चेत् यदि इत्युक्ते यदि इक्परिभाषा नास्ति इति चेत् तदा किं भवति आत् सन्ध्यक्षरव्यञ्जनानां मा भूत् यदि इदं सूत्रं नास्ति चेत् इको गुणवृद्धिः इति सूत्रमेव नास्ति इदानीं सार्वधातुक आर्धातुकयोः इति सूत्रमस्ति किं वदति सार्वधातुक आर्धातुकयोः परयोः अङ्गस्य गुणो भवति इति उच्यते अङ्गस्य गुणः कस्य अङ्गस्य सर्वरूपस्य अङ्गस्य यत्किमपि वा अङ्गं भवतु अङ्गम् इति अस्ति चेत् तर्हि तस्य गुणो भवति इगन्तं वा भवतु अनिगन्तं वा भवतु यत्किमपि भवतु तत्र गुणो भवति इदानीं या इति धातुः या प्रापणे इति धातुः ल्युट् प्रत्ययः किं रूपं यानम् इति रूपम् इष्टम् इदानीं या इति आकारान्तस्यापि गुणो भवति चेत् तर्हि किं भवति आकारस्य आकारः एव
ह्रस्व यकार अकारः ह्रस्वकारः ह्रस्वकार अकारः आकारस्य अदेङ्गुणः स्थाने अदेङ्गुणः इति स्थानेन्तरतमः इति क्रमेण ह्रस्वः अकारः अकारः भवति। स्थानेन्तरतमः इति कृत्वा आकारस्य स्थाने अकारः। इदानीं किं रूपं भवति तदा? यनम् इति रूपं भवति। यणम् यानम् इति इष्टं भवति, यनम् इति रूपम्। इदानीम् इक् परिभाषा नास्ति चेत् आकारस्यापि गुणप्रसक्तिर्भवति। आम् ग्लै इति धातुः, ग्लै ग्लै इति धातुः, ग्लै इति धातोः शप्रत्ययः अकारः। ग्लै इति धातोः शप्रत्ययः। इदानीं शप्रत्यये परे ऐकारस्य किं भवति? गुणप्रसक्तिरस्ति वा? सार्वधातुक आर्धधातुकयोः इक् परिभाषा नास्ति, इकः इति सूत्रमेव नास्ति। तदा किं भवति? ऐकारस्यापि गुणो भवति। ग्ले ग्ले इत्यस्य ग्लै इत्यस्य ग्ले इति भवति। तदनन्तरम् अयादेशः भवति। आयादेशः इष्यते, अयादेशः प्राप्नोति। ग्लायति इति रूपम् इष्टं, ग्लयति इति रूपं सिद्ध्यति। तर्हि अवगतं वा? आम् यदि इक् परिभाषा नास्ति चेत्। एवमेव उम्भिता इति एकं पदम्, उम्भिता उम्भिता इति एकं पदम्। उम्भ इति भकारान्तं पदम्। नाम किं महोदय? उम्भ उभि उभ उभि पूरणे इति धातु, पूर्णम् अर्थः। ओ धातु अस्ति वा? उभ उम्भ पूरणे इति, उभ उम्भ पूरणे इति धातुः। अस्तु। उभपूरणम् उम्भ इत्यपि पूरणम् इत्येव। इदानीम् उम्भ इति धातुः वर्तते। इदानीं भकारस्य किं भवति? गुणः प्राप्नोति। सार्वधातुक आर्धधातुकयोः परयोः गुणो भवति, अङ्गस्य गुणो भवति। उम्भ इति अङ्गं, तस्य भकारस्यापि गुणं कुर्वन्तु। भकारः ओष्ठस्थानिकः, अस्य स्थाने ओकारं कुर्वन्तु। अम्भोता भवति, उम्भोता। उभो उमो उमोता इति किमपि भवति। उमोयिता उम्वयिता एवं किमपि अनिष्टं रूपं भवति। अतः आकारस्य मा भूत्, ऐकारस्य सन्ध्यक्षरस्य मा भूत्, व्यञ्जनस्य च मा भूत्। यदि इक् परिभाषा न स्यात्, इकः इति पदं न स्यात्, गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धिः विधीयेते तत्र इकः इति षष्ठ्यन्तं पदं यदि न उपतिष्ठते तर्हि यानं, ग्लायति, उम्भिता इत्यादिषु अपि आकारस्य सन्ध्यक्षरस्य व्यञ्जनस्य च गुणप्रसक्तिः स्यात्। इदानीम् इक् परिभाषायाः सत्त्वे किं न भवति? आतसन्ध्यक्षरव्यञ्जनानां गुणप्रसक्तिर्नैव भवति। इकः एव भवति, अन्येषां न इति। अवगतं वा? आम्। यदि सूत्रे इकः इति पदं न स्यात्, अर्थात् इदं सूत्रमेव यदि न स्यात्, तर्हि आकारस्य सन्ध्यक्षराणाम् औकाराणां च स्थाने गुणवृद्धिः स्याताम्। सन्ध्यक्षराः इत्युक्ते एकार ऐकार ओकार औकाराः, ए ऐ ओ औ इति एते सन्ध्यक्षराः। व्यञ्जनानां च स्थाने गुणवृद्धिः स्याताम्, गुणवृद्धिः स्याताम्। तदिदानीं नियमात् वार्यते। अवगतं वा? इकः इति किमर्थम् उक्तम् इति चेत् एतदर्थम् उक्तम्। आत् सन्ध्यक्षरव्यञ्जनानां मा भूत् इत्येवमर्थम् इको इको गुणवृद्धिः इति सूत्रमस्ति इति मन्तव्यम्। अवगतं वा? आम् महोदय। एतत् सर्वमत्र एतदेव इदानीम् एतावत्पर्यन्तं यद्यदुक्तं तदेव अस्ति अत्र। पश्यन्तु पुनः। पुनर्वृद्धिग्रहणं किमर्थं करोति? इदानीं वृत्तौ किमर्थं पुनः वृद्धिः इति अनुवर्तते, गुणः इति पदं च अनुवर्तते। पुनः किमर्थं गुणवृद्धिः इति पदम् उपन्यस्यति भवान् इति? गुणवृद्धिग्रहणं किमर्थम् इति चेत् स्वसंज्ञया विधाने नियमार्थं। यत्र स्वसंज्ञाम् उच्चार्य यदा विधानं क्रियते, वृद्धिः भवति इति यदि वृद्धिर्भवति, तत्रैव इयं परिभाषा प्रवर्तते। गुणो भवति इति कृत्वा यदि गुणस्य विधानं भवति, तत्रैव इयं परिभाषा प्रवर्तते, अन्यथा न।
उदाहरणं पुनः गुणवृद्धिग्रहणं स्वसंज्ञया विधाने नियमार्थं। यदा स्वसंज्ञया विधानं भवति तस्मिन्नेव विषये नियमार्थम्। पुनर्गुणवृद्धिग्रहणं स्वसंज्ञया विधाने, विधाने इत्यत्र विषयसप्तमी, विधानविषये नियमार्थं, तस्मिन्नेव विषये नियमार्थम्, अन्यत्र न। तेन इहमाभूत् द्यौः पन्थाः सः इयम् इति। दिव औत् पथिमत्रिभुक्षामात् यदादीनामः इत्यादिषु अकारः औकारः आकाराः न वृद्धिगुणसंज्ञया विधीयेते, अतः नेयं परिभाषा तत्र उपतिष्ठते। तेन इष्टसिद्धिः। कथं कथं भवति इति ग्लान्स् कुर्मः एकवारम्, अवलोकयामः। द्यौः इति एकं पदं, द्यौः श्रुतं स्यात्, द्यौः दिवौ द्यावः, द्यौः दिवौ द्यावः इति प्रसिद्धं रूपं दृष्टं। तत्र द्यौः इति कथं सिद्ध्यति? दिव् इति धातुः, सुविभक्तिः प्रथमा विभक्तिः एकवचनम्। इदानीं दिव औत् इति सूत्रं। दिव औत्, दिव इति अङ्गस्य सौ परतः औकारादेशो भवति, न सर्वनामस्थाने परतः औकारादेशो भवति। दिव औत् इति सूत्रं। सर्वनामस्थानं सु, तस्मिन् परतः दिव् इति अङ्गस्य औकारादेशः। अयम् औकारः वृद्धिसंज्ञकः अस्ति वा न वा? आम्, अस्ति। वृद्धिसंज्ञकः अस्ति इति यदि इक्परिभाषा अत्र उपस्थिता भवति तर्हि किं भवति? दिवङ्गस्य अवयवभूतस्य इकारस्य औकारादेशः स्यात् इति दौ भवति। इति भवति। दिव् इत्यत्र इकारस्य स्थाने औकारादेशः, दौ सु इति भवति, रूपम् अनिष्टं भवति। इदानीम् औकारादेशः क्रियते परन्तु वृद्धिर्भवति इति उक्त्वा विधीयते वा? न, अत्र तु साक्षात् औ इत्यम् औकारमेव उच्चारयति सूत्रकारः। दिवः औत् इति औकारमेव साक्षात् उच्चारयति, अतः किं न भवति? अत्र इक् परिभाषा नैव भवति। कुतः? स्वसंज्ञया विधानं नास्ति। स्वसंज्ञया विधानं नास्ति। संज्ञामुच्चार्य गुणः भवति, वृद्धिः भवति इति संज्ञाद्वारा यदि आ ऐ औ अ ए ओ इत्येषां विधानं चेदस्ति तत्रैव इयं परिभाषा गच्छति, नो चेत् न। अवगतं वा? आं महोदय। अत्र दिव् इत्यत्र व इत्यस्य स्थाने एव औ किमर्थम्? अलोन्त्यस्य, अलोन्त्यस्य। आम् आम्, अधुना स्पष्टम्। अन्त्यस्य स्थाने भवति। इदानीम् इक्परिभाषा तु गच्छति न, नैव गच्छति, अतः किं स्यात्? अलोन्त्यस्य एव गच्छति। इदानीं दिव औत् सूत्रमस्ति वा महोदय? दिव औत् इति सूत्रं, दिव औत् इति सूत्रम्। अवगतं वा? आम् आम् महोदय। एवमेव पन्थाः, अत्र आकारादेशः विधीयते। पथिमत्रिभुक्षामात् इति सूत्रं सप्तमाध्यायस्य प्रथमे पादे वर्तते इदं सूत्रं 7.1। तत्र सर्वं प्रकरणम् उक्तमेव, तत्र प्रक्रिया उच्यते। अत्र पथिन् सु इति अस्ति, पथिमत्रिभुक्षाम् आत् इति सूत्रं। पथिन् मथिन् ऋभुक्षन् एतेषां किं भवति? आकारादेशो भवति। इदानीम् आकारः वृद्धिसंज्ञकः यद्यपि अस्ति तथापि आत् इति उच्चारितं सूत्रकारेण, न तु वृद्धिः इति। पथिमत्रि ऋभुक्षाम् आत् इति आकारः विधीयते, न तु वृद्धिः इति उच्चार्य आकारं विधीयते। आकारस्य विधानमस्ति, साक्षात् आकारस्य विधानमस्ति, संज्ञया विधानं नास्ति इति कारणेन इक् परिभाषा नैव प्रवर्तते। यदि न प्रवर्तते तर्हि किं भवति? इकारस्य आकारादेशः नैव भवति, नकारस्य एव अन्त्यस्य भवति। अवगतं वा? इतोत् सर्वनामस्थाने इति सूत्रेण इकारस्य अकारादेशः, थोन्थः इति सूत्रं, तेन थकारस्य न्थादेशः, पन्थाः इति रूपं भवति। तत्सर्वं तत्रैव एकवारं पुनः एकवारं परिशीलयन्तु। तदनन्तरं सः इति एकं रूपं। सः इति, सः प्रसिद्धं। तत् इति पदं, तत् इति प्रातिपदिकं, तस्य प्रातिपदिकस्य सु इति विभक्तिः। तत् सु पुल्लिङ्गे किं भवति? त्यदादीनाम् अङ्गानां विभक्तौ परतः अकारादेशो भवति। त्यदादीनाम् अह अकारः,
इदानीम् अकारः गुणसंज्ञकः अस्ति वा? आम् अस्ति, परन्तु गुणो भवति इति उच्चार्य अकारः विधीयते वा? न न अकारादेशः एव अस्ति। अकारादेशः साक्षात् विधीयते। साक्षात् हा, अकार हा, हा। अतः अत्र इक् परिभाषा नैव गच्छति। यदि इक् परिभाषा गच्छेत् तर्हि अयम् अकारः इक एव स्यात्, व्यञ्जनस्य न स्यात् इति कृत्वा तत् इति शब्दस्य अकारादेशः नैव एव स्यात्, नैव स्यादेव। तर्हि किं भवति? सः इति रूपं न सिद्ध्यति। तर्हि अकारादेशः व्यर्थः भवति वा इति चेत् इयम् इत्यादिषु गच्छति। इयम् इति एकं पदम्, इदम् इति पदम्, इदम् इति एकं त्यदादिषु पठ्यते। त्यदादिषु यद् इक् वर्तते, यत्र इग् वर्तते तस्य अकारादेशः भवति। ये अनिगन्ताः अथवा यस्य इगेव नास्ति, यस्य शब्दस्य इगेव नास्ति, तत्र त्यदादीनामः इति सूत्र न एव गच्छति इति इक् परिभाषा तत्र बाधां जनयति, बाधां जनयति, नाम दोषं जनयति। अतः अत्र इक् परिभाषा नैव गच्छति। कुतः? गुणशब्दद्वारा स्वसंज्ञया विधानं नास्ति। अवगतं वा? आं महोदय। इयम् इत्यत्रापि एवमेव। इयम् इत्यत्र इकारस्य न भवति, अपि तु अन्त्यस्य एव भवति। कुतः? अलोन्त्यपरिभाषा एव गच्छति। कुतः? इक् परिभाषा कुतो न भवति? त्यदादीनाम् अह इति साक्षात् अकारस्य गुणसंज्ञया विधानं नास्ति इति कारणे। अवगतं वा? स्पष्टं वा? आं महोदय। एतत् सर्वम् अस्य सूत्रस्य विवरणम्। इत्युक्ते इक् परिभाषा तत्र गच्छति यत्र स्वसंज्ञया गुणस्य वा वृद्धेः वा विधानं भवति। इक् परिभाषा क्वचित् अङ्गस्य विशेषकं भवति, क्वचित् अङ्गस्य इत्येव इक् इति पदस्य विशेषणं भवति। एतदुभयं क्वचित् क्वचित् दृश्यते। इकः इति षष्ट्यन्तस्य पदस्य उपस्थानात्। कुत्र च गच्छति इदं सूत्रं? यत्र साक्षात् स्थानिनः निर्देशः नास्ति चेत्, यत्र स्थानिनिर्देशः नास्ति चेत् तत्रैव गच्छति। कण्डीषन् द्वयं वर्तते। एकं कण्डीषन् तावत् आदिमं कण्डीषन् संज्ञया विधानम्, अपरं कण्डीषन् स्थानिनिर्देशाभावः। यदि एतद् उभयं तत्र वर्तते चेदेव इयं परिभाषा गच्छति। अत उत्सारधातु कुत्र वदव्रज हलन्तस्य अचः, हलन्तस्य अचः स्थाने वृद्धिः इति उच्यते। अतोल् रान्तस्य, लकारान्तस्य रेफान्तस्य अकारस्य स्थाने वृद्धिः तत्र उच्यते एव, स्थानिनिर्देशः क्रियते एव। संज्ञया विधानम् अस्ति, तत्र स्थानिनिर्देशोऽपि अस्ति। स्थानिनिर्देशः अस्ति इति कारणेन इयं परिभाषा नैव गच्छति। एतदुभयं स्यात्, कण्डीषन् द्वयम् अपेक्षितं। स्वसंज्ञया विधानं, स्थानिनिर्देशाभावः, एतद् उभयं यत्र वर्तते तत्र इयं परिभाषा गच्छति। अवगतं वा? तथा किं करोति? व्यञ्जनानां, सन्ध्यक्षराणाम्, आकाराणां गुणप्रसक्तिं, वृद्धिप्रसक्तिं च वारयति। अवगतं वा? आं महोदय। अस्तु, स्थापयामः। महोदय, नाम किं पर्यनुयोगः? कुत्र दृष्टं भवता? एकदेशद्वारेण समुदायस्य पर्यनुयोगो वेदितव्यः इत्युक्ते प्रश्नः। ओ ओके। पर्यनुयुङ्क्ते इत्युक्ते पृच्छति इत्यर्थः। पर्यनुयोगः प्रश्नः। धन्यवादः। प्रश्नः न्यासे उक्तं खलु? एवं न्यासे एवम् इदं वाक्यमस्ति। अवयवद्वारेण समुदायस्य पर्यनुयोगो वेदितव्यः। पर्यनुयोग इत्युक्ते प्रश्नः। एकदेशद्वारेण समुदायस्य उपरि आक्षेपः अथवा प्रश्नः। मतलब यहाँ पे इक अगर नहीं हो तो ऐसे इक के पद के बारे में, एक देश के बारे में पूछ रहे हैं, मतलब पूरे सूत्र के बारे में ही प्रश्न है, ऐसा है क्या? हाँ, जी। इकः अगर ये पद हम निकाल देंगे तो गुणवृद्धि शब्द का कोई मतलब ही नहीं है सूत्र में। तो इसका मतलब क्या है? पूरे सूत्र के ऊपर आक्षेप किया जा रहा है। अगर ये सूत्र ही नहीं होता, इकः ये पद हटाएंगे तो इस सूत्र का ही कोई औचित्य नहीं है।
तो अगर ये सूत्र ही नहीं होता तो क्या होता? तो हर जगह आकार के स्थान में भी वृद्धि गुण हो जाते, व्यंजनों के स्थान में भी गुण वृद्धि हो जाते, ऐसे संध्यक्षरों के स्थान में भी गुण वृद्धि हो जाती। तो इक परिभाषा के द्वारा ये नियम करता है कि हम सिर्फ इक के स्थान में ही गुण वृद्धि हो, जो इगंत ना हो तो उनके स्थान में गुण वृद्धि ना हो। स्पष्टं महोदय। स्पष्टं वा? अस्तु। अग्रिम बुधवासरे कक्षा न स्यात्। अहं